श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे सप्तविंशत्युत्तरशततमः सर्गः। भरद्वाजकृतः कुशलप्रश्नः। पूर्णे चतुर्दशे वर्षे पञ्चम्यां लक्ष्मणाग्रजः भरद्वाजाश्रमं प्राप्य ववन्दे नियतो मुनिम्। सोऽपृच्छदभिवाद्यैनं भरद्वाजं तपोधनं शृणोषि कच्चिद्भगवान् सुभिक्षानामयं पुरे। कच्चिच्च युक्तो भरतः जीवन्त्यपि च मातरः एवमुक्तस्तु रामेण भरद्वाजो महामुनिः प्रत्युवाच रघुश्रेष्ठं स्मितपूर्वं प्रहृष्टवत्। पङ्कदिग्धस्तु भरतः जटिलस्त्वां प्रतीक्षते पादुके ते पुरस्कृत्य सर्वं च कुशलं गृहे। त्वां पुराचीरवसनं प्रविशन्तं महावनं स्त्रीतृतीयं च्युतं राज्यात् धर्मकामं च केवलम्। पदातिं त्यक्तसर्वस्वं पितुर्वचनकारिणं सर्वभोगैः परित्यक्तं स्वर्गच्युतमिवामरं दृष्ट्वा तु करुणापूर्वं ममासीत् समितिञ्जया। कैकेयीवचने युक्तं वन्यमूलफलासिनं साम्प्रतं सुसमृद्धार्थं समित्रगणबान्धवं समीक्ष्य विजितारिं त्वां मम प्रीतिरनुत्तमा। सर्वं च सुखदुःखं ते विदितं मम राघव यत्त्वया विपुलं प्राप्तं जनस्थानवधादिकम्। ब्राह्मणार्थे नियुक्तस्य रक्षितुः सर्वतापसान् रावणेन हृता भार्या बभूवेयम् अनिन्दिता। मारीचदर्शनं चैव सीतोन्मथनमेव च कबन्धदर्शनं चैव पम्पाभिगमनं तथा सुग्रीवेण च ते सख्यं यच्च वाली हतस्त्वया मार्गणं चैव वैदेह्याः कर्मवातात्मजस्य च विदितायां च वैदेह्यां नळसेतुर्यथा कृतः यथा वादीपिता लङ्का प्रहृष्टैर्हरियोथपैः सपुत्रबान्धवामात्यः सबलः सहवाहनः यथा विनिहतः सङ्ख्ये रावणो देवकण्टकः। समागमश्च त्रिदशैः यथा दत्तश्च ते वरः सर्वं ममैतद्विदितं तपसा धर्मवत्सला। अहमप्यत्र ते दद्मि वरं शस्त्रभृतां वरा अर्घ्यम् अद्य गृहाणेदम् अयोध्यां श्वो गमिष्यसि। तस्य तच्छिरसा वाक्यं प्रतिगृह्य नृपात्मजः बाढमित्येव संहृष्टः धीमान् वरमयाचत। अकाले फलिनो वृक्षाः सर्वे चापि मधुस्रवाः
फलान्यमृतकल्पानि बहूनि विविधानि च भवन्तु मार्गे भगवन् अयोध्यां प्रति गच्छतः। तथेति च प्रतिज्ञाते वचनात् समनन्तरम् अभवन् पादपास्तत्र स्वर्गपादपसन्निभाः। निष्फलाः फलिनश्चासन् विपुष्पाः पुष्पशालिनः शुष्काः समग्रपत्रास्ते नगाश्चैव मधुस्रवाः। सर्वतो योजनात्रीणि गच्छताम् अभवंस्तदा। ततः प्रहृष्टाः प्लवगर्षभास्ते बहूनि दिव्यानि फलानि चैव कामादुपाश्नन्ति सहस्रशस्ते मुदान्विताः स्वर्गजितो यथैव। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 27 सर्गः।